आरूढभक्तिगुणकुञ्चितभावचापयुक्तैः शिवस्मरणबाणगणैरमोघैः निर्जित्य किल्बिषरिपून् विजयी सुधीन्द्रः आनन्दमावहति सुस्थिरराज्यलक्ष्मीं ध्यानाञ्जनेन समवेक्ष तमः प्रदेशं भित्त्वा महाबलिभिरीश्वरनाममन्त्रैः दिव्याशितं भुजगभूषणमुद्वहन्ति ये पादपद्ममिह ते शिव ते कृतार्थाः बोधारतामुदवः यदपेक्षया श्रीभूधार एव किमतः सुमते लभस्व केदारमाकलितमुक्तिमहौषधीनाम् पादारविन्दभजनं परमेश्वरस्य आशापाशक्लेशदुर्वासनादि भेदोद्युक्तैर्दिव्यगन्धैरमन्दैः आशाशाटीकस्य पादारविन्दं चेतःपेटिं वासितां मे तनोतु कल्याणिनं सरसचित्रगतिं सवेगं सर्वेङ्गितज्ञमनघं ध्रुवलक्षणाढ्यं चेतस्तुरङ्गमधिरुह्य चरस्मरारे नेतः समस्तजगतां वृषभाधिरूढ। भक्तिर्महेश पदपुष्करमावसन्ति कादम्बिनीव कुरुते परितोषवर्षं सम्पूरितो भवति यस्य मनस्तटाकः तज्जन्म सस्यमखिलं सफलं च नान्यत्। बुद्धिस्थिरा भवितुमीश्वरपादपद्मा सक्ता वधुर्विरहिणीव सदा स्मरन्ति सद्भावना स्मरणदर्शनकीर्तनादि सम्मोहितेन शिवमन्त्रजपेन विन्ते सदुपचारविधिष्वनुबोधितां सविनयां सुहृदं समुपाश्रितां मम समुद्धर बुद्धिमिमां प्रभो वरगुणेन नवोढवधूमिवां नित्यं योगि मनः सरोजदल सञ्चारक्षमस्त्वत्क्रमः शम्भो तेन कथं कठोरयमराड्भक्ष कवाटक्षतिः अत्यन्तं मृदुलं त्वदङ्घ्रियुगलं हामे मनश्चिन्तया एतल्लोचनगोचरं कुरु विभो हस्तेन संवाहये।